भगवान विष्णु के 1008 नाम। विश्वम विष्णु, वशाकतारा, भूताभव्या, भवत्प्रभु, भूताकृत, भूताभृत, भावो, भावोत्मा, भूता भावना, भूतात्मा, परमात्मना, मुक्तानाम, अव्याया, पुरुषः, क्षेत्रनाथाय, अक्षरा, योगा, योगविदां, प्रधानं पुरुषेशवराः, नारसिंहा वपु, श्रीमान, केशवा, पुरुषोत्तमा, सर्वाः, सर्वास, शिवाः, स्तंच, भूतादिः, निधिरवाय, संभावय, भावनाय, भर्ताय, प्रभानवा, प्रभाहु, ईश्वराः, स्वयंभू, स्वयंभुः, आदित्याय, पुष्करारसाय, महास्वनाय, अनादिनिधाय, धाताय, विद्याताय, धातुरामाय, अपरामेहाय, ऋषिकेशाय, पद्मनाभ, अमरा प्रभुना, विश्वकर्मा, मानु, तवस्थवा, स्थवाविस्था, स्थाविरो, अग्राया, सावता, कृष्णो, लोहिताकाशः, प्रतारधनाः, प्रभोतदास, त्रिकाकुब्धामा, पवित्रां, मंगलम, ईशान, प्राणादाः, प्राणो, ज्येष्ठाः, श्रेष्ठाः, प्रजापिताः, हिरण्यगर्भाः, भूगर्भाः, माधवाय, मधुसूदनाय, ईश्वराय, विक्रमाय, दानवी, मेधावी, विक्रमा, क्रमा, अनुतमाः, दुरादर्शाः, कृताजनाः, कृतिः, आत्मावान्, सुरेशाः, शरणं, शर्मा, विश्वारीता, प्रजाभावा, आहा, संवत्सराः, विलाः, प्रत्यायाः, सर्ववरदानाः, अजाः, सर्वेश्वराः, सिद्धाः, सिद्धिः, सर्वसिद्धिः, अच्युतम्, विशाखपीः, अमेयात्मा, सर्वयोगा विनिश्रित, वासु, वासुमनाः, सत्याः, समात्मा, संहिता, समः, अमोघा, पुंडरारिक्षाः, वृक्षकर्माः, वृक्षाकृताः, रुद्राः, बाहुशिराः, बभ्रूर, विष्णुवायोनीन, शुचि सर्वाः, अमृताः, शाश्वताः, स्थाणुर, वरारोहा, महात्मापाः, सर्वागाः, सर्वाविद्वानुः, विश्वागेशनाय, जनार्दनाय, वेदाः, वेदाविद, अव्यानगाः, वेदागाः, वेदाविद, कवाहि, कवि, लोकाध्यासाः, सूर्यादायक्षो, धर्मादयाक्षाः, कृता अकृताः, चतुर्माताः, चतुर्मयोहं, चतुर्मदशस्त्राः, चतुर्भुजाः, भ्राजसूर, भोजनाः, भोक्ता, सहिष्णुः, जगादिजाः, अनागाः, विजयाः, जेटा, विश्यायोनिः, पुनर्वसुः, उपेन्द्राः, वामनाः, प्रामासुः, अमोघाः, शुचिः, उर्जिताः, अनिन्द्राः, समग्राः, सारग्राः, धृत्यात्मा, नियामो, यमा, वेद्यायः, वैद्यायः, सदा योगी, वीराः, माधवो, मदयुध, अतीन्द्रियो, महामायो, महात्सोः, महाबलाय, महाबुधिर, महावीराय, महाशक्तिः, महाद्युतीय, अनिर्देशाय बापुः, श्रीमानाय, अमेयात्मा, महादृढृक, महाशिवाशाः, महीवर्ता, श्रीनिवासाय, सत्ताम, अनिरुद्धाः, सुरान्दाहो, गोविन्दाः, गोविदाम, पैटपतिः, मरीचिः, दमनाः, हमसाः, सुपर्णाः, भुजागोतामाः, हिरण्यायभाः, सुतापाः, पद्मनाभं, प्रजापिताय, अमृत्युवः, सर्वदृक्, सीमाः, सीमः, संधाता, संधिमान, स्थिराः, अजाः, दुर्मर्शनाः, साताः, विश्रु आत्माना, सुरारिः, गुरुतमाः, धमा, सत्याय, सत्यप्रकाशमाः, निमिषाः, अनिमिषाः, श्रागवी, वाचापतिर उदारादिः, अग्रानिः, ग्रामनिः, श्रीमानाः, न्यायाय, नेताः, समीर्णाः, सहस्रामोर्धा, विश्वात्मा, शाहराक्षाः, सहस्रप्रात, आवर्तनाः, निविडात्मा, समर्विता, संप्रदामानाः, आहासंवर्तकाः, वनिः, अनिलाः, धरनिधाराः, सुप्रसादाः, प्रसन्नात्मा, विश्वादृक्,
विश्वाभुक् विभुः सत्कर्ता सत्कृता साधुर्जहनुः नारायणाः नराः असंख्याय अपरमितात्मा विशिष्टाः शिष्टाकृत शुचिः सिद्धार्थाय सिद्धासंकल्पाय सिद्धिदाः सिद्धिसाधनाः विसाहि विसाभाः विष्णुः विशापर्वा वृष्ठोदराः वरदानाः वर्धमानाः विविक्ताः श्रुतिसाग्रः सुभुजाय दुर्दुदाः वागमी महेन्द्राः वसुदाः वसुः नैकरूपो विहारूप शिपिविस्ताः प्राकाशस्नाः ओजस्तेजोद्युतिद्राः प्रकाशमात्मना प्रतापाना रिद्धाः स्पष्टाक्षरो मंत्राः चंद्रमासुः भास्कराद्वितीय अमित्रामासूदो भावो भानुः शशिबिन्दुः सुरेशवराः अनुसाधाम जगतास सेतुः सत्यधर्मपराक्रमाय भूता भव्या भवननताय पवनाय पावनाय अनलाः कामाः कामाकृत कंताः कामाः कामप्रदा प्रभु युगादिकृत युगावर्ताः नैकामाः महाशासनाः अदृश्याय व्यक्रातरूपाय सहस्रजित अनंताजित इसाता इस्ताः विशिष्टाः शिस्तेस्ताः शिखंडी नहुषाः वृषाः क्रोधाः क्रोधाकृतकर्ता विश्वाबाहु महीद्राः अच्युतः प्रताहिताः प्रणाः प्रणानादाः वासावाजु वानुजाः आपम निधि अधिष्ठामम् अपरामाताः प्रतिष्ठातीताः स्कंदाः स्कंदधरा ध्रुवाय वराधाय वायुआय वासुदेवाय बृहत्भानु आदिदेवाय पुरंदराय अशोकाः तारणाः ताराः शूराः शौर्यैः जानेश्वराः अनुकूलाः सातावत्राः पद्मी पद्मनिभीकेशनाः पद्मनाभाः आरविंदिक्षाः पद्माग्रगर्भाः शरीरावृत महार्तिः ह्रीदाः विधात्मा महाक्षाय गरुधवजाः अतुलाः शराभाः भीमाः समायोजनाः हवीराहरीय सर्वालक्षणाय लक्ष्मीवान् सम्मिनितीयाः विक्षिराः रोहिताः मार्गाः हेतुः दामोदराः सः महदीद्राय महाभागो वेगावान् अमितास्नाः उद्भव शोभानाः देवाः श्रीगर्भाः परमेश्वराय कारानाम कर्ता विकर्ता गहनाः गुहाः वायुसाः वयावस्थानाः समस्थानाः स्थानदाः ध्रुवाः पराधिः परमापस्ताः तुस्ताः पुस्ताः सुभयक्षस्नाः रामाः विरामः विराजो मार्गाः नेयाः नायाः अनन्यायः वीराय शक्तिमातं श्रेष्ठाः धर्माः धर्मविद्युत्माः वैकुण्ठाः पुरुषाः परानाः परानदाः परानवाः पृथुः हिरण्यगर्भाः शत्रुगर्भाः व्याप्ताः वायुः आदियोगसजाः ऋतुः सुदर्शनाः कालः परमेष्ठजेति परिग्रहाः उग्रहाः संवत्सराः दक्षाः विश्रामाः विश्वादक्षिणा विस्तारा स्थावारास्थानानो प्रमानाम बीजामायायम् अर्थाः अनर्थाः महाकोशाय महाभोगाः महाबंधनाय अनिर्विना स्थाविस्ता अभूव धर्मायुद्धपा महामका नक्षत्रानेमिर नक्षत्रिय क्षमाः क्षमाः समीहानानाः यजनाः इजाय महेज्याय क्रतुः सतराम सतामगतीय सर्वाधारी सिंह विमुक्तात्मा सर्वजानो जनाममुक्तामं सुवार्ताः सुमुखाः सुक्षमाः सुघोषाः सुखादाः सुहरित मनोराः जीताक्रोधाः वीराबाहुर्वीदारणाः स्वापनाः श्वासाः व्यापी नैकात्मा नैककर्मकृत वत्सराः वत्सालाः वत्सी रत्नागर्भाः
धन से सावाराः धर्मयुग धर्मकृत धर्मी सत अस कस आश्रम अभिजानाता सहस्रामासुर विधाता कालनाशनाः गभास्तिनिमेह सत्वास्ताः सीमाः भूता महेश्वराय आदिदेवाय महादेवाय देवासाः देवाभृतगृह उत्तराः गोपाति गोपात जनागमाय पुरात्नाः शरीराभूतभृत भोक्ता कपीन्द्राः भूरि दक्षिणाः सोमापाः अमृतापाः सोमाः पुरुजित पुरुषत्ताः सतमाः विनायाः जयाः सत्यासन्धाः दासार्धाः सात्वात्मं पैठपतिः जीवाः विनायतीय साक्ष्य मुकुन्दाय अमिताविक्रमाय आम्भोनिधिर् अनन्तात्मा महाधिदाधीशः अन्ताकाः अजाः मराः स्वाभमाय जीतामित्राः परमोन्मताः अनादाः नन्दाः नन्दाः सत्याधर्माः त्रिविक्रमाः महर्षिः कृताजनाः मेदिनपतेः त्रिपादाः त्रिदासकायक्षो महाश्रिघ्नाः कृत्यान्तरिक्त महावाराहो गोविन्दाः सुशेषनाः कंकागंडी गुयो कबीराः गहनाहो गुप्ताः चक्रा गदाधराय वेदाः सभागाः अजिताः कृष्णाः ध्रियाय शंकरास्नो श्रुत्यं वरुणाः वारुणाः वृक्षाः पुष्करासाः महामनाः भगवानाय भागवाः आनन्दे वनामाली हल्यायुद्धाय आदित्याय ज्योतिर्दाय सहिष्णुत्वा गतिस्माः सुधाधनाय खंडापरासुर दारुणाः द्रवीणप्रदाः दिवक्स्पृक सर्वाद्रिकवायो वाचास्पतिरयोजनाः क्रीस्मानाय समागाः सम निर्वाणां भीषाजं भीषकं समन्याकृतं समाः शान्ताः निष्ठाः शान्तिः प्रन्यायं शुभागर शान्तिदाः सर्ताः कुमुदाः कुवलेस्याः गोहिताः गोपातिः गोपता वृषभाचक्षो वृषाप्रियाय अनिवर्तिनी निवर्तात्मान समक्षपिता खेमाकृत शिवाः श्रीवत्सावक्षाः श्रीवक्षाः श्रीवशाः श्रीपातिः श्रीमातानां श्रीवासाः श्रीपतिः श्री आत्मान श्रीदाः श्रीशः श्रीशानीवाः श्रीनिधिः श्रीविवाहनाः सर्दराः श्रीकराः श्रेयाः श्रीमाना लोकात्रयाय श्राय सवक्षाः सवंकाः सातंदाः नंदिः ज्योतिर्गणेश्वराय विजितात्मा विंध्यात्मा सत्कीर्तिः चिन्नामासाय उदीरनाः सर्वाक्तचक्षुः अनिशाः साहवस्तास्थिराः भूष्याय भूषणाः भूतिः विशोकाः शोकनाशाः अर्चिष्मान अर्चिताः कुंभाः विष्णुधात्माना विशोधाना अनिरुद्धाय अपरातिराः प्रतिमनाः अमिताविकनाः कालानेमीनाः वीराः सहासोरी सूराजनेश्वराः त्रिलोकात्मा त्रिलोकेशाः केशवाः केशिहा हरि कामदेवा
कामपल्लाः कामी कान्ताः कृतागमाः अनिर्देश्य बापुः विष्णुः वीराः अनन्ताः धनञ्जयाय ब्राह्मणमन्याय ब्रह्माकृत ब्रह्मा ब्रह्मा ब्रह्माविवर्धनाः ब्राह्मदीय ब्राह्मणाः ब्राह्मी ब्राह्मजनो ब्राह्मणाप्रिया महाकर्कामो महाकर्मा मदिताः महोरगाः महाक्रतुः महावाज्याय महायज्ञाय महावाय स्थावाय स्थाप्याय श्रोतं स्तुत्य स्तोता रणाप्याय पूर्णाः पुरायताय पुण्याय पुण्याकीर्तिर अनाम्याय मनोजाः तीर्थाकारो वसुदेताः वसुप्रदाः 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 वासुदेवो वासुः वासुमानाः हविः सद्गतिः सत्कृतिः सत्ता सद्धोतियं सद्भूतिः सत्पार्यायनाय शूरासेस्नाः यादव श्रेष्ठाः सन्निवाः श्रियामनुषाः भूतास्मानो वासुदेवाः सर्वाय सुनिदाय अन्नदाय दाप्रदाय दर्पदा दृप्ताः दुर्धराः अजता प्रजातीय विश्वामूर्तिः महामूर्तिर्दीप्तामूर्तिर् अमूर्तिमान अनिकामूर्तयः अव्याप्ताः शतामूर्तिः शतानमाः एकाः नैकाः सवाः कः किं यत् तत् पद्म अनुक्तामं लोकाबन्धुर्लोकनाथाः माधवाय भक्तावत्सलाय सुवर्णाभरणाः हिमनागाः वारंगाः चन्दनागन्धी वीराः विषामा शूनाः घृतासिः अकालाः अचलाः चलाः अमानी मानादाः मान्याय लोकास्वामी त्रिलोकाद्रिक सुमेधा मेधाजमाः ध्यान्याय सत्यामेधाय धरादाः तेजो बृहस्सो धृतिधर्दाः सर्वास्त्रस्त्रावृताम्राः प्राग्रह निग्रह व्याघ्रः नैकासिंग्राः गदाग्रजाः चतुर्मूर्ताः चतुर्मूर्तिः चतुर्बाहु चतुर्योगा चतुर्गतिः चतुरात्मा चतुर्भवास चतुर्वेवादि एकापात समावर्ताः निवृत्तात्मा दुर्ज्याय दुरतिराक्रमाः दुर्लाभाः दुर्गामाः दुर्गाः दुरावासाः दुराः शुभानगाः लोकासारगाः सुतन्तुः तन्तुवर्धानाः इन्द्राक्रमा महाकर्मा कृतिकर्मा कृतागमाः उद्भावनाय सुन्दराः सुन्दाः रत्नाभाय सुलोचनाः अक्राः वजसात्नाः शृङ्गिः जयन्ताः सर्वाजिजयै सुर्वनाबिन्दुः अक्षोभ्याय सरावाग्री वर्षस्वेराः महाहृदाय महागर्ताः महाभूताः महानिधिः कुमुदाः कुनुन्दराः कुन्दाः प्रचनाय पावनाय अनिलाः अमृतासाः अमृतापापुः सर्वाजना सर्वाक्तोमुखा सुलाभाः सुरवताः सिद्धाः शत्रुजितः चतुर्तुरपापाः न्याक्रोधाः युदुम्बराः अस्वस्था चानोरान्ध्रा निसोन्धाः सहस्राचिः सप्ताजीवाय सप्तैदाः सप्तावाः अमूर्तिः अनागाः असिन्त्यो भ्याकृत भ्यासनाः अनु बृहत् कृष्णाः स्थूलाः गुणाभृत निरुगुणाः महान अधृताः स्वाधृताः सवास्याय प्रगावासाः यं सर्वदनाय भारावृत कथातीय योगी योगिसाः सर्वाकामदाः आशर्माः शर्माणाः श्यामाः सुपर्णाः वायुवाः धनुर्धराय धनुर्वेदाः दण्डाः दमायिता दमा अपराजिताय सर्वसाः अनियता नियामा अम्यामा सत्वामान सतातिविकाः सत्याय सत्यधर्मा परायणाय अभिप्राय
प्रियायाय अराह प्रियाकृत प्रीतिवर्धनाः विहाय गतिः ज्योतिः सुरुचिः हुताबुक विभुक रविः विरोचनाः सूर्यायः सविता रविलोचना अनन्ताः हुताबुक भोक्ता सुखन्धा नयकाजा अग्रजा अनिर्विना सदामर्षिः लोकाधिस्रां नाम अद्भुताः सन्नत्तामाः कपिलाः कपीः अप्यायाः स्वस्तिदाः स्वस्तिकृत स्वस्ति स्वस्तिभुक स्वस्ति दक्षिणाः अराउद्रः कुंडली चक्री विक्रमी उरिजातः उरिजात्साः सादिताः शादशाः श्रीश्रीराः सर्वरीकारा अकुरार पेशालाः दक्षिसाः दक्षिणाः समीनामं वाराः विद्वातमाः विताव्याय पुण्या सर्वा कीर्तनाः उत्तरनाः दुष्कृताः पुण्याय दुहवप्ना नासपाः वीराः रक्षणाः सन्ताः दिवानाः पर्यावसिष्ठः अनन्तारूपाः अनन्तश्रियः जितामणियो भायापहा चतुरसराः गभीरात्मा विदिशा व्याजिषाः दिशा अनादि भूरभुवो लक्ष्मीः सुरवीराः रुचिरारन्धाः जन्नाः जनाजना मंदिर भीमाः भीमा पराक्रमाः अधरा अनिलाय अधाता पुष्पाः प्राजारा ऊर्ध्वर्गा सत्पटाचारा परान्दाः प्राणावा पाना प्रमाणानिलाय प्राणीवृत प्राज्मनाय विनाय तत्वतं तत्वावित एकात्मा जन्मामृत्युजागृताय भूरभुवाय तराः ताराः सविताः पवित्रमात्मानः पवित्मा प्रापिप्तामाः यजनाः यजनापीताः यजनापतिः यज्वा यजनाग्रह यजनावानाहनाः यजनावृत यजनाकृत यजनी यजनाभुक यजनासाधनाय यजनातकृत यजनागुस्यम् आनम आनन्दाः आत्मयोनिः स्वां जातीय बकीस्नाः सामाज्ञाय देवाग्निनन्दाय शास्ता क्षितिसाः पापास्नाः शंखाभृत नंदाकी चक्री सनागः धन्वा गदाधराय रत्नांगापानिगाः अक्षोभ्याय सर्वाप्रहानयुद्धाय पुराणवासुः वागामी सुरेश्वराः महास्नाः तंतुवर्धनाः इंद्राकर्मा महाकर्मा इति श्री विष्णु सहस्रनाम श्रोतम। मंगलम भगवान विष्णु मंगलम गणध्वज मंगलम पुंडरीकाक्ष मंगलायतनोहरि शांताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकांतं कमलनयनं योगनिद्रा वंदे विष्णु चरणं नमो नमः। श्री लक्ष्मीनारायण भगवान की जय, शालिग्राम देवता की जय, एकादशी माता की जय, सत्यनारायण भगवान की जय, लक्ष्मीनारायण भगवान की जय।